ज्ञानप्रभां वितरन् सदा विराजते नवभास्करः ज्ञानप्रभां वितरन् सदा विराजते नवभास्करः केन्द्रीय संस्कृत विश्वविद्यालय उदात्त गुणाकरः केन्द्रीय संस्कृत विश्वविद्यालय उदात्त गुणाकरः प्राचीनबोध परम्परा संवाहको बुधमण्डितो नवशोधबोध परम्परा परिपालनेऽपि च पंडितः वेदांग वेद पुराण दर्शन काव्यशास्त्र सुधाकरः केन्द्रीय संस्कृत विश्वविद्यालय उदात्त गुणाकरः केन्द्रीय संस्कृत विश्वविद्यालय उदात्त गुणाकरः विविधाधुनिक संसाधनैः सज्ज सुरम्य कलेवरो नाना परिसरो भारते भरते प्रशस्त यशस्सरः यो नो जानः स नो महानिति घोषपोषण तत्परः केन्द्रीय संस्कृत विश्वविद्यालय उदात्त गुणाकरः केन्द्रीय संस्कृत विश्वविद्यालय उदात्त गुणाकरः नवदृष्टिशक्ति समूर्जितो नवयोजना परियोजनो नवनीतिरीति समुन्नतो नवकल्पना रचनाचनः नवलोपलब्धि विभासितो गुरुवाग्विलासमनोहरः केन्द्रीय संस्कृत विश्वविद्यालय उदात्त गुणाकरः केन्द्रीय संस्कृत विश्वविद्यालय उदात्त गुणाकरः केन्द्रीय संस्कृत विश्वविद्यालय उदात्त गुणाकरः। वाचिक स्वागत पहले लिखा है, गुरुजी बोल रहे पहले ये स्वागत करो फिर वाचिक। अधिमञ्चम् उपस्थितानाम् अतिथीनां स्वागतार्थं सर्वप्रथमम् अत्र सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतिचर महोदयाः अस्य परिसरस्य निदेशक चर महोदयाश्च प्रोफेसर अर्कनाथ चौधरी महोदयाः अत्र मुख्यातिथिरूपेण सम्प्राप्ताः। तेषां स्वागतार्थम् अहं निदेशक महोदयम् अनुरुन्धे यत् कृपया रामकामप्रदानेन माल्यार्पणेन च अतिथीनां स्वागतं विदधतु। एवमेव अत्र सारस्वतातिथ्येन सम्प्राप्ताः सन्ति जोधपुरनगरात् आध्यात्मिक गुरवः स्वामी ओम चैतन्यजी महाराजाः। तेषामपि स्वागतम् अत्र निदेशक महोदयेन सह निदेशक महोदयेन च तत्र स्वागतं क्रियते। उभेपि प्रार्थ्यन्ते यत् कृपया महोदयानां स्वागतम्। विशिष्टातिथि रूपेण अत्र संस्कृत भारती राजस्थानम् इत्यस्य क्षेत्र संघटन मंत्री श्रीमान कमल शर्मा महोदयाः उपस्थिताः सन्ति।
एतस्य कार्यक्रमस्य संयोजक महोदयाः अपि च एतस्य परिसरस्य निदेशक महोदयाः प्रार्थ्यन्ते स्वागतं विधातु। राङ्कवप्रदानेन माल्यार्पणेन च सर्वेषामपि अतिथीनां स्वागतम् अत्र विधीयते। कार्यक्रमस्यास्य अध्यक्ष अध्यक्षाः सन्ति अस्माकं परिसरस्य निदेशक महोदयाः प्रोफेसर रमाकान्त पाण्डेय महोदयाः। महोदयानामपि स्वागतं विधातुम् अहं संयोजक महोदयं सर् सर्वा एतस्य समारोहस्य संयोजक महोदयं प्रोफेसर श्रीधर मिश्र महोदयम् आह्वयामि। यद् निदेशक महोदयानां स्वागतं कुर्युः। केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य सह निदेशक महोदयाः प्रोफेसर श्रीशिराम महोदयाः अपि अत्र उपस्थिताः सन्ति। सह संयोजक महोदयाः प्रार्थ्यन्ते महोदयानां स्वागतं विदधातु। सर्वासामपि प्रतिस्पर्धानां संयोजकः आसन् अस्माकं व्याकरणविद्याशाखायाः वरिष्ठाचार्याः प्रोफेसर श्रीधर मिश्र महोदयाः। संयोजक महोदयानां स्वागतार्थम् अहं निदेशक महोदयं सह संयोजक महोदयं च आह्वयामि यत् संयोजक महोदयानां स्वागतं भवेत्। व्याकरण विद्याशाखायाः एव वरिष्ठाचार्याः प्रोफेसर विष्णुकान्त पाण्डेय महोदयाः सह संयोजकरूपेण स्वकीयां भूमिकाम् अत्र निर्व्यूढवन्तः। महोदयानां स्वागतार्थम् अपि अहं निदेशक महोदयं सह निदेशक महोदयं प्रार्थये यत् महोदयानां स्वागतं कुर्वन्तु। नैव अत्र अधुना समुपस्थितानां सर्वेषामपि अतिथीनां निर्णायकानां अन्येषां सर्वेषामपि वाचिकस्वागताय अपि च एतस्य समारोहस्य प्रतिवेदनप्रस्तुतये अहम् आह्वयामि प्रोफेसर विष्णुकान्त पाण्डेय महोदयं संयोजक महोदयाः। हाँ त्वं सम्माननं भवेत् ततः परम् अरे ठीक है अभी आता है किरण आज
अभी होना ही है। ठीक है, ठीक है, अस्तु अस्तु इदानीं समेषां परिकल्पितमस्ति। हाँ, ठीक है किरण, देखो मैं कागजों में इधर है क्या? लाभ में देख नहीं है। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। मान्याः यथा वयं जानीमः यत् प्रतिवर्षमिव अस्मिन् वर्षेऽपि राजस्थानराज्यस्य शास्त्रीया प्रतिस्पर्धा दिनद्वये अस्माभिः आयोजिता। अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य जयपुरपरिसरेण आयोजिता। तत्र तावत् त्रयस्त्रिंशत् प्रतिस्पर्धाः सञ्जाताः। तासु प्रतिस्पर्धासु तावत् 12 संस्थाः तावत् आगताः। प्रतिस्पर्धित्वेन 12 संस्थाः अत्र भागं गृहीतवत्यः। अथ च ताभ्यः संस्थाभ्यः 97 छात्राः अत्र भागं गृहीतवन्तः इति अस्माकं समेषां कृते तावत् गौरवमस्ति यत् प्रतिस्पर्धित्वेन 12 संस्थाः आगताः अथ च 97 प्रतिस्पर्धिनः आगताः। तेषु तावत् प्रतिस्पर्धिषु प्रतिस्पर्धा जाताः। तत्र निर्णयः अस्माभिः स्वीकृतः एव। तत्र इयं च प्रतिस्पर्धा अस्माभिः आयोजिता। पंचसु सत्रेषु तावत् इयं प्रतिस्पर्धा आयोजिता। तत्र आदौ उद्घाटन आसीत्। ततः परं भोजनात् प्राक् सत्रमासीत्। भोजनात् प्राक् यत् सत्रं तत्र यावन्ति भाषणानि आसन् तानि सर्वाणि अपि भाषणानि अस्माभिः तावत् आचरितानि। तत्र सर्वाणि अपि भाषणानि आयोजितानि। अथ च भोजनात् परं यः कालः आसीत् षष्ठे दिनाङ्के तत्र सर्वाः अपि शलाका प्रतिस्पर्धा अस्माभिः आयोजिताः। ततः परम् अद्य सप्तमदिनाङ्के प्रातः स्पर्धाद्वयम् अस्माभिः आयोजितं। तत्र क्विज रूपा एका प्रतिस्पर्धा आसीत्। अपरा च प्रतिस्पर्धा अक्षर श्लोकी प्रतिस्पर्धा भी अस्माभिः अद्यैव प्रातः आयोजिता। तत्र देशस्य महान्तः विद्वांसः निर्णायकत्वेन आगताः। तेषां निर्णयः अस्माभिः स्वीकृतः। सर्वेपि मान्यमान्याः निर्णायकाः तथा आचार्य सत्यप्रकाश दुबे महोदयाः, अथ च आचार्य पूर्णचंद्र उपाध्याय महोदयाः, आचार्य रामनारायण झा महोदयाः, आचार्य ईश्वर भट्ट महोदयाः, आचार्य प्रमोद कुमार शर्मा महोदयाः, आचार्य ब्रजभूषण ओझा महोदयाः तथा विधानैके तावत् निर्णायकाः तस्मिन् तावत् प्रतिस्पर्धा समारोहे आगताः। अतः आदौ तेभ्यः सर्वेभ्यः अपि निर्णायकेभ्यः एकतन्त्रेण परिसरपक्षतः हार्दं कार्तज्ञं विनिवेदयामः। अथ च हार्दं स्वागतम् अभिनन्दनम् अस्मिन् सम्पूर्ति सत्रे पंचमे सत्रे इदं सम्पूर्ति सत्रं तावत् प्रचलति। अस्मिन् सम्पूर्ति सत्रे तेषां समेषामपि निर्णायकानां हार्दिकम् अभिनन्दनं वर्तते। अथ च यावत्यः 12 संस्थाः समागताः तासां समासामपि संस्थानामपि तावत् अस्मिन् सम्पूर्ति सत्रे हार्दं स्वागतम् अभिनन्दनं कुर्मः। ततः च प्रतिस्पर्धिनः आगताः तेषामपि हार्दं स्वागतम् अभिनन्दनं वयं कुर्मः। यथा वयं जानीमः यत् सम्पूर्ति सत्रेषु तावत् देशस्य
प्रख्याता तावत् अतिथयः समागताः सन्ति। यथा आचार्याः अर्कनाथ चौधरी महोदयाः एतान् अर्कनाथ चौधरी महोदयान् तावत् के न जानन्ति, को न जानाति सम्पूर्णेऽपि भारते। तावत् अथवा विश्वस्मिन्नपि विश्वे एते सुप्रतिष्ठिता आचार्याः सन्ति। एतेषां कृते ये अस्माकं मुख्यातिथयः सन्ति तेषां कृते सर्वदैव ब्रवीमि यत् अधीतबोधाचरणप्रचारणैः अध्ययनमपि बाल्यावस्थायाम् आचार्यैः कृतं, तत् च प्रबोधनमपि कृतं, व्यवहारः विद्या वर्तते। अतः तादृशाः अस्माकं मुख्यातिथयः सन्ति सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतिचराः, अथ च अस्माकं जयपुर परिसरस्य निदेशकचराः आचार्याः अर्कनाथ चौधरी महोदयाः मुख्यातिथित्वेन वर्तन्ते। अतः हार्दं स्वागतं तेषां महोदयानां वयं कुर्मः। तच्च अस्मिन् सम्पूर्णसत्रे सारस्वतातिथिरूपेण समागताः सन्ति स्वामी ओम चैतन्य जी महाराज महोदयाः। एतेषामपि एतु जोधपुरे चैतन्य मिशन ट्रस्ट वर्तते, तत्र तावत् प्रमुखत्वेन एते स्वामी महाराजाः सन्ति। तत्र सारस्वतातिथित्वेन झटित्यम् अस्माभिः सर्वैः तावत् अस्माकं निर्देशकैः उक्तं यत् भवन्तः अस्माकं या संस्था वर्तते तत्र भवन्तः आगच्छन्तु। झटित्येव तावत् एते स्वामी महाराजाः झटित्येव तावत् अङ्गीकृतवन्तः। अतः तादृशेभ्यः महाराजेभ्यः स्वामी चरणेभ्यः प्रणतिपूर्वकं हार्दिकं स्वागतं वयं परिसरपक्षतः कुर्मः। अथ च इदानीं विशिष्टातिथिरूपेण ये प्राप्ताः सन्ति ते तथैव सरलाः सन्ति। तेषां कृते तावत् इदं वाक्यं भवतु परहति। गीतायाम् एकं वाक्यं वर्तते, कर्मण्येवाधिकारस्ते मा फलेषु कदाचित्। एते कर्मणि कुशलाः सन्ति, तावत् कर्मणि तदैव सदैव प्रवृत्ताः भवन्ति। तादृशाः तावत् संस्कृतभारत्याः क्षेत्रसङ्गठनमन्त्रिणः आचार्याः श्रीमन्तः कमलसन् महोदयाः सम्प्राप्ताः सन्ति। तत्र भवतामपि हार्दं स्वागतम् अभिनन्दनं वयं कुर्मः। अथ च येषां सन्निर्देशने सर्वोऽपि कार्यक्रमः अस्माभिः समनुष्ठितः ते भवन्ति अस्माकं परिसरस्य यशस्विनः निदेशकाः आचार्य रमाकान्त पाण्डे महोदयाः। एते सरलहृदयाः सन्ति, अतः तादृशेभ्यः सरलहृदयेभ्यः आचार्य प्रवरेभ्यः निदेशकेभ्यः प्रणतिपूर्वकं हार्दं स्वागतम् अभिनन्दनं कुर्मः। त्वदीयं वस्तु गोविन्द तुभ्यमेव समर्पये। अथ च सनिदेशकत्वेन मञ्चे वर्तन्ते अस्माकं सर्वेषां सुपरिचिताः, एतेपि अतीव सरलाः सन्ति, अथ च न्यायप्रियाः सन्ति। तादृशाः सनिदेशकाः आचार्य श्रीशराम महोदयाः। एतेपि आदौ वैयाकरणाः सन्ति, ततः परं तावत् शिक्षाशास्त्रे ते गताः। ततः तादृशेभ्यः वैयाकरणेभ्यः अथ च शिक्षाशास्त्रविद्भ्यः आचार्य श्रीशराम महोदयेभ्यः अपि हार्दं स्वागतम् अभिनन्दनं कुर्मः। हार्दं स्वागतम् अभिनन्दनं कुर्मः। अस्माकं ये संयोजकाः सन्ति सर्वस्यापि कार्यक्रमस्य ते भवन्ति आचार्याः श्रीधरमिश्र महोदयाः। एतानपि सर्वे वयं जानीमः एव। एतेपि सुप्रतिष्ठिताः आचार्याः वैयाकरणाः सन्ति। अतः आचार्याणां श्रीधरमिश्र महोदयानामपि त्वदीयं वस्तु गोविन्द तुभ्यमेव समर्पयित कृत्वा तावत् हार्दं स्वागतम् अभिनन्दनं कुर्मः। हार्दं स्वागतम् अभिनन्दनं कुर्मः। अस्माकं शैक्षणिक सहनिदेशकाः सन्ति आचार्य बोधकुमार झा महोदयाः। एतेषां तावत् निर्देशनम् अस्माभिः सर्वदैव प्राप्यते। अतः तादृशेभ्यः सहनिदेशकेभ्यः आचार्येभ्यः बोधकुमार झा महोदयानामपि हार्दिकं स्वागतम् अभिनन्दनं वयं कुर्मः। तावत् अथ च धन्यवादपूर्वकम् अतः एव तावत् चतुर्थी अपि मया कृता, अथ च षष्ठी अपि मया कृता। धन्यवादकं स्वागतम्। अथ च IQAC निदेशकाः सन्ति, तावत् तेषां सर्वदैव तावत् यदा कदापि वयं स्मरामः यत् ईश्वरभट्ट महोदयाः इदानीं भवतां तावत् अपेक्षा अस्ति। ते तथैव सरलाः सन्ति, झटित्येव अस्माकं समेषाम् अभ्यर्थनाम् अङ्गीकृत्य आगताः भवन्ति। तादृशेभ्यः IQAC निदेशकेभ्यः आचार्य ईश्वरभट्ट महोदयानामपि
हार्दं स्वागतम् अभिनन्दनं कुर्मः। हार्दं स्वागतम् अभिनन्दनं कुर्मः अस्माकं YS रमेश महोदयाः। एते संस्कृताय समर्पितजीवनाः सन्ति। अतः आचार्य YS रमेश महोदयानामपि हार्दं स्वागतम् अभिनन्दनं कुर्मः। अथ च अस्माकं समितिसदस्याः अत्र तावत् रात्रिं दिवं कार्यं कृतवन्तः। तेषां समेषामपि समितिसदस्यानां हार्दं स्वागतम् अभिनन्दनं कृत्वा अथ च सुसञ्चालिका वर्तते विपाशा जैन महोदया। तासामपि हार्दं स्वागतम् अभिनन्दनं कुर्मः। ज्ञाताज्ञातरूपेण ये अत्र साहाय्यं दत्तवन्तः तेषां समेषां तावत् हार्दम् अभिनन्दनं कृत्वा विरमामि। धन्यवादः। धन्यवादाः आचार्येभ्यः। अधुना अहं सह निदेशक महोदयं आचार्यं प्रोफेसर शीश्राम महोदयम् आह्वयामि यत् स्वकीयोद्बोधनेन अस्मान् अनुगृह्णन्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। राजस्थान राज्य स्तरीय शास्त्रीय प्रतियोगितायां उपस्थिताः सर्वेपि अस्मिन् सभागारे सर्वेषां हार्दिकम् अभिनन्दनं स्वागतम्। विभिन्नानां प्रतियोगितानाम् अत्र आयोजनं जातम्। अतः सर्वप्रथमम् अस्माकं मञ्चे विराजमानाः सन्ति मुख्यातिथिरूपेण प्रोफेसर अर्कनाथ चौधरी महोदयाः। एते कुलपतिचरः सोमनाथ संस्कृत विश्वविद्यालयस्य। अतः अहम् एतेषां परिसरे हार्दिकम् अभिनन्दनं स्वागतं च व्याहरामि। विशिष्टातिथ्येन समागताः सन्ति श्रीमान् कमल शर्मा, क्षेत्र संगठन मंत्री, संस्कृत भारती राजस्थानम्। एतेषामपि अभिनन्दनं स्वागतम्। सारस्वतातिरूपेण स्वामी ओम चैतन्य जी अत्र आगताः सन्ति। एतेषामपि परिसरे अभिनन्दनं स्वागतम्। परिसरस्य निदेशकः प्रोफेसर रमाकान्त पाण्डे महोदयः एतेषां मार्गदर्शने अस्य कार्यक्रमस्य सफल सञ्चालनं जातम्। एतदर्थम् आचार्य रमाकान्त पाण्डे महोदयानामपि हार्दिकम् अभिनन्दनं स्वागतं च करोमि। प्रोफेसर श्रीधर मिश्र महोदयः येषां संयोजकत्वे तथा च प्रोफेसर विष्णुकान्त पाण्डे महोदयानां च ससंयोजकत्वे अयं कार्यक्रमः सफलतां प्रति याति। अग्रिमपङ्क्तौ विराजमानाः सर्वेपि मम ज्येष्ठ आचार्याः, बान्धवाः, मित्राणि, प्रियांश छात्राः। भवन्तः सर्वेपि जानन्ति यत् एतादृशानां कार्यक्रमाणाम् आयोजनेन किं भवति। शास्त्रीय स्पर्धा वर्तते। सर्वप्रथम शास्त्रं किम् अस्ति, लौकिकं किं भवति, लौकिकं किं भवति तद्विषये इदानीं वयं न वदामि। केवलं शास्त्रं किं कर्तव्यं, किं न कर्तव्यं, किम् आचरणीयं, किं न आचरणीयं, यस्य ज्ञानं येन माध्यमेन भवति तद् भवति शास्त्रम्। अतः शास्त्रम् अस्माकं जीवने कथम् आगच्छति। पाठ्यक्रमं वयम् आचरामः, सर्वे पठामः, परं पाठ्यक्रमेण साकमपि क्रियाद्वयं। प्रथमा भवति पाठ्यसहगामी क्रिया, द्वितीया च पाठ्येतर क्रिया। को-करिकुलर एक्टिविटीज, एक्स्ट्रा करिकुलर एक्टिविटीज। प्रत्येकं मानवस्य व्यक्तित्व विकास यावत् पर्यन्तं न भवति, केवलं पाठ्यक्रमं पूर्तिं कृत्वा यदि वयं समाजे गच्छामः तर्हि अस्माकं व्यक्तित्वे तादृशी गतिः न आगमिष्यति यादृशी पाठ्यसहगामी क्रियाणाम् आयोजनेन पाठ्येतर क्रियाणां यदि अस्माकं भूमिका अस्ति, अस्माकं योगदानम् अस्ति, तर्हि जनाः स्वीकरिष्यन्ति अयं मानवः उत्तम व्यक्तित्वशीलः। एतदर्थं स्पर्धासु भागग्रहणम् अवश्यमेव कर्तव्यम्। विजयी भवामि न भवामि तद्विषये मा चिन्तयतु। जय पराजय अन्य विषयः। कुत्र अस्माकं स्थानं भविष्यति, कुत्र न भविष्यति तदपि न चिन्तनीयम्। यतो हि अस्माकं प्रथमं कार्यम् अस्ति संग्रामे प्रवेशः।
यतो हिंदी एका उक्ति वर्तते, गिरते हैं ससवार ही मैदान जंग में, वो तिल्फ क्या गिरेंगे जो घुटनों के बल चलते हैं। यावत् पर्यंतम वयम संग्रामेण भवामहे तावत् पर्यंतम न वक्तुं पारयामः यत् अस्माकं गति कीदृशी अस्ति। समयात् पूर्वमेव यदि वयं समर्पणं कुर्मः तर्हि अस्माकं महती महता नास्ति। महत्वं तदस्ति किं प्रतियोगितानां माध्यमेन न केवलं भाषा प्रवाह अस्माकं समीचीनतया विकासं प्रति गच्छति। अतः भाषायाः विकासः भवति प्रतियोगितानां माध्यमेन, स्पर्धा माध्यमेन। द्वितीयं सृजनात्मक शक्तेः विकासः, क्रिएटिविटी आगच्छति अस्माकं जीवने। तेनैव साकं बौद्धिक विकासः, झटिति उत्तरं कथं वयं दातुं शक्नुमः, कस्मिन् समये कस्य प्रश्नस्य उत्तरं किं भविष्यति। झटिति अस्माकं मेधा कीदृशी आवश्यकी तस्मिन् समये भवति तस्य ज्ञानं भवति। एतदर्थं बौद्धिक ज्ञानं, सृजनात्मक बौद्धिक तार्किक क्षमतायाः विकासः अपि भवति। यथा वाद विवाद प्रतियोगिता भवति, कदाचित् आशुभाषण प्रतियोगिता भवति, कदाचित् श्लोक पूर्ति प्रतियोगिता भवति, अक्षर श्लोक की प्रतियोगिता भवति। तत्र तार्किक क्षमता आवश्यकी भवति, केन प्रकारेण प्रयोगः कर्तव्यः। अतः प्रतियोगितानां माध्यमेन अस्माकं जीवने एका समरसता आगमिष्यति, सजगता आगमिष्यति, सरलता आगमिष्यति, पुनश्च अस्माकं व्यक्तित्वस्य विकासः सम्यक्तया भविष्यति। अतः व्यक्तित्वस्य कृते किम् आवश्यकं? विद्या वपुषा वाचा वस्त्रेण विनयेन एव च वकारैः पञ्चभिर्युक्तः नरः सर्वत्र संस्यते। एतदर्थम् एते गुणाः अस्माकं जीवने स्युः, अस्माकं चरित्रे स्युः। यदि चरित्रवान् नास्ति तर्हि तस्य जीवनं निरर्थकम्। यतो युक्ति अस्ति, अस्माकं शास्त्रेषु अपि वर्तते, वृत्तं यत्नेन संरक्षेत् वित्तं मेति च याति च क्षीणो विततक्षीणो वृत्ततस्तु हतो हतः। एतदर्थं वृत्तस्य रक्षणं भवेत्, व्यक्तित्वस्य उन्नयनं भवेत्, अस्माकं गुरुजनानां समादरं भवेत्। ये अस्माकं श्रोतारः सन्ति ते कथम् अस्माकम् अनुकरणं करिष्यन्ति, केन प्रकारेण अग्रे वयं गच्छामः। एतदर्थम् एतासां प्रतियोगितानाम् आयोजनं भवति। भवन्तः सर्वेपि अत्र आगत्य भागं गृहीतवन्तः। पुनश्च ये मार्गदर्शकाः सन्ति, देशस्य विभिन्नेभ्यः कोणेभ्यः अत्र समागताः सन्ति, तेषामपि अहम् अभिनन्दनं करोमि, स्वागतं च करोमि। यत् भवन्तः अत्र आगत्य कष्टं सोढ्वापि प्रतियोगितायां भागं गृहीतवन्तः, एतदर्थं परिसरपक्षतः पुनः भवताम् अभिनन्दनम्। अग्रेपि भवन्तः जयपुर परिसरे अवश्यमेव आगच्छन्तु। सर्वेषाम् एकतन्त्रेण अभिनन्दनं, स्वागतं, धन्यवादं च वितीर्य विरमामि। धन्यवादः। धन्यवादाः। बुद्धिर्यस्य बलं तस्य इति उक्तिः प्रचलिता एव अस्ति। सैव बुद्धिं तामेव बुद्धिं वर्धयितुं शास्त्राणि अत्यावश्यकानि। अतः शास्त्रीय स्पर्धा इयं प्रतिवर्षं सञ्चाल्यते। अस्मिन् सम्पूर्ति समारोहे अधुना अहम् उद्बोधनार्थम् आह्वयामि संस्कृत भारती राजस्थानस्य क्षेत्र संगठन मंत्री श्रीमान कमल शर्मा महोदय, ये अद्य विशिष्टातिथिरूपेण अत्र समुपस्थिताः सन्ति। तान् महोदयान् अहं प्रार्थये। केंद्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरे शास्त्रस्पर्धायाः समापन कार्यक्रमे अद्य मञ्चे उपस्थिताः परम विद्वांसः आदरणीय अर्कनाथ चौधरी महोदय, एतस्यैव विश्वविद्यालय परिसरस्य निदेशकाः आदरणीय रमाकान्त पाण्डेवर्य, परम पूज्य स्वामिनः ओम चैतन्यजी महाराज, एतस्य परिसरस्य सह निदेशकः आदरणीय प्रोफेसर श्रीशराव महोदय, सह संयोजकाः आदरणीय अस्माकं श्रीधर मिश्रवर्य, सह संयोजकः विष्णुकांत पांडे महोदय,
मम पुरतः पृष्टा अहं राजस्थाने प्रथमं केन सह मम परिचयः अभवत् इति पृच्छन्ति चेत् आदरणीय वाईएस् रमेश महोदयः प्रथमपरिचितः। ततः परम् अन्यैः सह परिचयः। अतः तादृशज्येष्ठाः अन्ये सहनिदेशकाः प्रियमित्राणि, अत्र शास्त्रस्पर्धा आसीत्। वयं सर्वेपि इदानीं ये बालाः सन्ति, युवानः सन्ति, तान् दृष्ट्वा आनन्दिताः भवामः। एते एव अग्रे गत्वा शास्त्रस्य रक्षणं कर्तुं समर्थाः भविष्यन्ति इतोपि सम्यक्तया। शास्त्ररक्षायाः आवश्यकता का इति वयं सर्वेपि जानीमः। शास्त्राणि रक्षितानि चेत् राष्ट्रमपि रक्षितं भवति। अतः राष्ट्ररक्षायै शास्त्ररक्षा आवश्यकी। एतद् उदाहरणं वयं जानीमः। वैदेशिकाः भारतस्य उपरि आक्रमणं कृतवन्तः। नालन्दा, तक्षशिला सदृशानां विश्वविद्यालयानां ज्वालनं कृतवन्तः। तत् किमर्थम् इति तत्र शास्त्राणां भण्डारः आसीत्। अग्रे शास्त्राणि पठितुं न शक्नुयुः भारतीयाः इति विचिन्त्य एव तेषां नाशं कृतवन्तः। अतः शास्त्रं रक्षितं चेत् राष्ट्रमपि रक्षितं भवति, राष्ट्रं रक्षितं चेत् शास्त्रमपि रक्षितं भवति। अन्योन्यसम्बन्धः अस्ति द्वयोः। अतः उत्तरदायित्वं द्वयमपि अस्माकम् उपरि अस्ति। ततः पूर्वं शास्त्रशिक्षणात् पूर्वं भाषा अपि उत्तमा भवेत्। बहुत्र इदानीं केन्द्रीयविश्वविद्यालयं विहाय अन्यत्र यत्र कुत्रापि वयं गच्छामः संस्कृतविभागः भवति। आचार्यः तु संस्कृतेन किञ्चित् भाषन्ते, किन्तु MA PhD इत्यादि अध्ययनरताः छात्राः तु संस्कृतेन भाषितुं न शक्नुवन्ति। संस्कृतेन वक्तुमेव न शक्यते चेत् शास्त्रस्य रक्षणं कथं भविष्यति इति एकः प्रश्नः अस्माकं मनसि आयाति। अतः शास्त्ररक्षणम् अनिवार्यम्। ततः पूर्वं भाषा अपि उत्तमा भवेत्, सम्भाषणमपि सम्यक् भवेत् इति संस्कृतभारती विशेषनिवेदनं करोति। अतः तदा तदा संस्कृतभारती वदति सम्भाषणात् शास्त्ररक्षणं प्रति। आदौ सम्भाषणं, तेनैव सह पुनः शास्त्राणां रक्षणं च अस्माभिः करणीयमस्ति। नो चेत् शास्त्रस्य ज्ञानं तु भवति, किन्तु संस्कृतं भाषा इति अपि अस्ति, भाष्यते अनया भाषा इति। अतः उभयविधं कार्यमपि अस्माभिः करणीयमस्ति। बहुत्र केवलं परीक्षायाः उत्तीर्णतायै एव अध्ययनं भवति। तेन कारणेन संस्कृतजगतः या ख्यातिः आसीत्, इदानीमपि अस्ति, सा ख्यातिः क्रमशः धूमिला जायमाना अस्ति। किमर्थम्? इदानीं युवानः युवतयः PhD MA शिक्षाशास्त्री इत्यादि पठन्ति। एकमेव लक्ष्यं भवति, कथमपि इतः उत्तीर्य अहम् उद्योगं प्राप्नोमि। सः एकः एव उद्देश्यः अस्माभिः त्यक्तव्यः अस्ति। सः उद्देश्यः तु स्यात् एव, उदरमस्ति, कुटुम्बः अस्ति, अतः उदरपूरणाय काचित् व्यवस्था तु रचनीया एव, किन्तु मम जीवनस्य लक्ष्यं केवलम् उद्योगप्राप्तिः इति एव न स्यात्। तदर्थम् अस्माभिः कश्चन प्रयत्नः अपि करणीयः अस्ति। वर्तमानसमये शोधविषयः शास्त्रस्य विषये चलति। संस्कृते विशालशोधग्रन्थाः, विशालशोधस्य सम्भावना अस्ति, किन्तु बहवः जनाः इदानीं शोधे किं लिखन्ति? तानि एव पदानि, कालिदासस्य बाणभट्टस्य च तुलना, अमुकस्य तुलना, तेन समाजस्य किं प्रयोजनं वर्तमानकाले? तादृशाः शोधग्रन्थाः भवेत्, येन येषां शोधग्रन्थानां पठनेन, अध्ययनेन, प्रकाशनेन च समाजः अपि लाभान्वितः भवेत्। 200 वर्षेभ्यः प्राक् संस्कृतं समग्र विश्वे आसीत्, किन्तु इदानीं संस्कृतं समग्र विश्वे नास्ति यथा वयम् अपेक्षां कुर्मः। किमर्थं? कारणं किं स्यात् इति वदामः चेत् 200 वर्षात् आरभ्य संस्कृतेन विश्वाय किं दत्तम् इति चिन्तयामः चेत् उत्तरमेव आगच्छति। संस्कृतेन योगः, आयुर्वेद, विज्ञानम् इत्यादि बहवः विषयाः विश्वाय दत्ताः, किन्तु 200 वर्षेभ्यः अस्माभिः किं दत्तम्? तदर्थं जनाः किमर्थं संस्कृतं प्रति आकर्षिताः भवन्ति? एषोऽपि प्रश्नः अद्य समाजस्य पुरतः, अस्माकं पुरतः विद्यते। अतः अस्माभिः सम्भाषणात् शास्त्ररक्षणं प्रति गन्तव्यमस्ति।
वयं सर्वेपि सम्भूय एतत् कार्यं करिष्यामः इति कश्चन एकः अधिकारी अस्ति IPS अधिकारी तेन एकं वाक्यं लिखितं मम कण्ठस्थं नास्ति इत्यनेन कारणेन तेन लिखितम् एकं वाक्यम् अहं पठित्वा मम विषयं समापयामि 5 निमेषात्मककालः इति निर्दिष्टः अस्ति अतः सेवानिवृत्तकपि IPS अस्ति के अरविन्दरावः सः एकस्मिन् पुस्तके लिखति अद्यत्वे शास्त्रपण्डितानां वैरल्यं दृश्यते सः संस्कृतज्ञः न यद्यपि IPS अस्ति अग्रे संस्कृतम् अधीतवान् सामान्यम् अद्यत्वे शास्त्रपण्डितानां वैरल्यं दृश्यते 25 वर्षेभ्यः प्राक् महाविद्यालयेषु अपि बहवः शास्त्रपण्डिताः आसन् कालक्रमेण प्रणाल्यां महत् परिवर्तनं सञ्जातम् शास्त्रविषयाणां न्यूनीकरणम् अन्यविषयाणाम् अनुप्रवेशः अभवत् अद्यतनेषु पण्डितेषु छात्रेषु च शास्त्रपाटवं न्यूनं जातम् यदा शास्त्रस्य ह्रासः भवति तदा साहित्यक्षेत्रे सामाजिकक्षेत्रे उत्तमानां लेखकानाम् अभावः भवति शास्त्र अनभिज्ञानां संस्कृत अनभिज्ञानां चापि प्रवचनकाराणां साम्राज्यं वर्धते इदानीं तत्र तत्र भागवतकथाकाराः सन्ति अन्य कथाकाराः सन्ति शास्त्रस्य ज्ञानं तु नास्ति किन्तु बहु कथां कुर्वन्ति शास्त्रज्ञानं तत्परि यदि अभविष्यत् तर्हि इतोपि उत्तमम् अभविष्यत् ये धर्मविषय शास्त्रम् अनभिज्ञ संस्कृत अनभिज्ञा चापि प्रवचनकाराः विराजन्ते यैः धर्मविषया न बोध्यन्ते अपि च धर्मसम्मोहः एव सम्पाद्यते अतः राष्ट्रहिताय समाजहिताय च संस्कृतपण्डितानां संस्कृतविदुषां च निर्माणम् अनिवार्यम् इति तस्य कथनम् इति उक्त्वा अहम् अत्रैव विरमामि नमो नमः धन्यवादः धन्यवादाः महोदयेभ्यः अस्मिन्नेव क्रमे जोधपुरतः समागताः स्वामी ओम चैतन्यजी महाराजाः तान् अपि अहम् अनुरुन्धे यत् कृपया स्वकीयोद्बोधनेन अस्मान् अनुगृह्णन्तु सभी लोग 3 बार ओंकार बात करेंगे सीधे बैठ जाएंगे लंबी गहरी सांस भरेंगे छोड़ती हुई सांस के साथ ओंकार में ओ सांस भरेंगे ओ फिर से सांस भरेंगे ओ सहना ववतु मान विद्विषति विद्यार्थीगण भी आपस में वार्तालाप कर रहे हैं तो मैं चाहूंगा थोड़ी देर आप मुझे देख लें मैं आपको देख लूं वो वाला देखना नहीं समझना है जो कहते हैं बाहर निकलो फिर देख लूंगा
सबसे पहले मंचस्थ जितने भी आचार्य हैं उन सभी को, सन्मुख बैठे हुए जितने आचार्यगण हैं उन सभी को, और मेरे प्रिय अनुज अग्रज अग्रजा सभी को हार्दिक धन्यवाद करता हूँ कि ऐसे महत्वपूर्ण कार्यक्रम में आमंत्रित किया जिसके लायक मैं बिल्कुल नहीं हूँ। यदि लायक है तो ये भगवती शक्ति की कृपा है, और विशेष करके अग्रज पांडे जी और हमारे विष्णु पांडे जी, इनका प्रेम है कि बुलाया, इसके लिए मैं आभारी भी हूँ। और मैं भगवान से प्रार्थना करता हूँ कि दीर्घायु प्रार्थना। वैसे आपको जैसा बताया थोड़ा देर आप कि लायकियत बिल्कुल नहीं है, लेकिन मेरे जिस तरह से वक्तृत्व से और आचरण से थोड़ा बहुत कुछ क्या हो तो उसको ग्रहण कर लीजिएगा, नहीं है तो कोई बात नहीं, आप सुनते हैं। वैसे भी बहुत कुछ छोड़ने में आप माहिर है कि नहीं। मैं आने से पहले पांडे जी से पूछा कि मुझे बताना क्या है, कार्यक्रम क्या है, तो बोले कार्यक्रम का पीडीएफ भेज दिया आपने। तो देखा, भीतर से डर भी गया, अरे इतने बड़े बड़े विद्वानों को बुला रखा, मैं क्या करूंगा उसे। उन्होंने कहा मैं क्या करूंगा, बोले आपको आना है। मैंने कहा बोलूंगा क्या, बोले आप कुछ ऐसा बोलिए जो विद्यार्थियों के लिए भी और वहां बैठे आचार्यों के लिए भी और हम सभी के लिए उपयोगी भी। विद्यार्थी जिससे जीवन में आगे बढ़े, आचार्यों का जीवन जिससे दिशा को प्राप्त हो जाए, और हम सभी को आशीर्वाद प्राप्त हो जाए। और अतिथि भी जोरदार बनाया, शाश्वत अतिथि। इसका अर्थ बड़ा गंभीर और गहन है, इसके लायक में बिल्कुल भी नहीं। यह जो प्रतियोगिता रखी गई, किस विषय पर रखी गई, शास्त्र शास्त्र के ऊपर रखी गई। उसका अध्ययन विद्यार्थियों को कितना है और उसके प्रति आस्था कितनी है, तो उसको कितना अपने जीवन में उतार सकते हैं। 2 दिन से चल रही है, निश्चित रूप से हम सभी ने खूब आनंद भी लिया। बिल्कुल, प्रतियोगिता में मैंने देखा है ऐसे विद्यार्थी काल में मैं भी जाता रहा, जो आनंद आना चाहिए वो आनंद ले नहीं पाता है विद्यार्थी। आचार्य को होता है कि प्रतियोगिता करानी है, और विद्यार्थी को होता है कि कब मेरा नंबर आएगा, मेरी जो तैयारी है कितनी अच्छी वहां पर मैं प्रेजेंट कर, कौन क्या बोल रहा है उस पर बहुत विशेष ध्यान जाता नहीं। इसलिए कि नहीं, सबको अपनी सुनाने की पड़ी रहती है कि मेरा नंबर आएगा, मुझे जीतना है। और उसी प्रतियोगिता में जीतना है, ये शास्त्र की प्रतियोगिता है, उसमें मैं विजयी बनूं। ध्यान ही नहीं दे पाता है कि यह जो प्रतियोगिता है केवल विजयी बनाने के लिए नहीं है, यह क्षणिक विजय के लिए नहीं है, हमेशा हमेशा के लिए विजयी बनाने के लिए आवश्यकता रखी गई और आचार्यों ने अनुग्रह कर दिया है। अच्छा, मैं आप सबसे पूछूंगी, शास्त्र के ऊपर प्रतियोगिता भी है, शास्त्र अध्ययन का फल क्या है? क्या प्रतियोगिता में सम्मिलित होने से पहले मन में ऐसा कुछ आया कि शास्त्र अध्ययन का फल क्या है? यदि नहीं आया तो आना चाहिए था, यदि किसी के भीतर आया तो बड़ी अच्छी बात है। मैंने जो कुछ भी थोड़ा बहुत पढ़ा है
उसके आधार पर आप सभी से निवेदन करता हूँ। भगवान शंकराचार्य जी ने विवेक चूड़ामणि ग्रंथ में कहा, अविज्ञाते परे तत्वे शास्त्राधिस्तु निष्फला। विज्ञाते भी परे तत्वे शास्त्राधिस्तु निष्फला। यदि आपने शास्त्रीय प्रतियोगिता, विशेष करके शास्त्रों से संबंधित प्रतियोगिता में भाग लिया है और भाग लेकर के भगवान शंकराचार्य की वाणी को चरितार्थ किया तो आप विजयी हो। यदि उस वाणी को अपने जीवन में हम नहीं ले आ पाए तो अभी क्या पराजित हो गए? नहीं, विचारणीय। सच्ची विजय तो वही है कि तत्व का ज्ञान चाहिए। इसी के लिए वैदिक सनातन संस्कृति में जितने भी शास्त्र हैं सब इसी प्रवृत्ति के लिए हैं। और मैं आपसे निवेदन करूं, शास्त्र तो सीधे सीधे कहते हैं प्रवृत्ति का फल है निवृत्ति, निवृत्तिस्तु महाफला। प्रवृत्ति का फल प्रवृत्ति नहीं है, प्रवृत्ति का फल है निवृत्ति। शास्त्र अध्ययन का फल शास्त्र का बोझ ले लेना अपने ऊपर नहीं है। शास्त्र अध्ययन का फल है उस परम तत्व को जो मोक्ष रूप है, जो सुख रूप है, आनंद रूप है, निर्भयता रूप है, शांति रूप है, उसको अनुभव करने, यह उसका फल है। क्योंकि शास्त्र में ही कहा, या विद्यासा आप सभी बोधवान हैं। क्या इन पंक्तियों पर कभी ध्यान जाता है? क्या इन पंक्तियों को कभी जीने की हम कोशिश करते हैं? यदि ध्यान नहीं जाता है, जीने की कोशिश नहीं करते, तो अविज्ञाने परे तत्वे शास्त्राधिस्तु निष्फला। प्रिय भाई बहनों, आचार्यगण, सभी से निवेदन करते हैं कि हम जाएं। और हम बड़े सौभाग्यशाली हैं, बड़े भाग्यवान हैं जो यहाँ पर विराजमान है। जितने भी लोग आए हैं, जो भी इस प्रतियोगिता में सम्मिलित हुए, सभी भाग्यवान हैं। क्या भाग्य है कि विद्या को जानने का, तत्व को जानने का, अंदर बढ़ जाने का अवसर हमारे पास है। लेकिन बड़ी विडंबना है, हम लोग मुक्त तो होना चाहते हैं, मुक्त नहीं, मरने का नहीं, ये समझ लेना। हम लोग मुक्त तो होना चाहते हैं, सुखी तो होना चाहते हैं, आनंदित होने चाहते हैं, शांत होना चाहते हैं, लेकिन विडंबना क्या है? अधिभूत में ही होना चाहते हैं। आदि भौत धरातल पर ही सभी लोग मुक्त होना चाहते हैं, सुखी होना चाहते हैं, शांत होना चाहते हैं, निर्भय होना चाहते हैं, निर्द्वंद होना चाहते हैं, निश्चिंत होना चाहते हैं। अच्छा, मैं आप सबको बोर तो नहीं कर रहा हूं? मैं अगर कर रहा हूं तो मेरा 5 मिनट समय है। और देखो, मैं 10 मिनट पहले ही ले चुका हूँ, लेकिन चूंकि निवेदन किया था कि इस बात हो जो सबके लिए उपयोगी हो, तो 2 मिनट और लूंगा। यह यथार्थ है कि नहीं? हम भौतिकता की दौड़ में लगे हुए हैं, यही सच है। और मैं आपसे निवेदन करूं, यह जो भौतिकता की मुक्ति है, यह 33.3% ही है। आप किसी तरह से पास हो जाते हैं किसमें? सुखी होने के लिए। यदि पूरी तरह से भौतिकता को आपने प्राप्त कर लिया और विवेक से सुखी होना चाहते हैं, तो आधिदैविक रूप से, आध्यात्मिक रूप से जब संपन्न हो जाएंगे, तो आप समझ लीजिए कि 100% आप मुक्त हो गए और 100% आप सुखी हो गए, हम सभी। और देखो, इसी के लिए हम सभी का जीवन है। जीवस्य तत्व जिज्ञासा न तो अर्थाय ते। इस मनुष्य जीवन का एकमात्र लक्ष्य है कि त्रिविध रूप से
भौतिक आदि दैविक आध्यात्मिक रूप से हम संपन्न हो जाएं, सुखी हो जाएं और इसी जीवन में, इसी मनुष्य शरीर में, इसी मनुष्य देह में, क्योंकि अथ चेदवेगी तद सत्यमस्ति न चेदिहावेगीन महति विनश्यति। यहाँ पर रहते हुए हमने सीख लिया, समझ लिया, जान लिया तो जान लिया, और नहीं जान पाए महति विनष्टि, हम विनाश को प्राप्त करेंगे। इसलिए हम सभी से निवेदन करते हैं कि हम सभी अपने जीवन में शास्त्र को इस रूप में ला पाए तो ही आनंद होगा, अन्यथा पढ़ने पढ़ाने की बात होगी। एक छोटी सी बात और आपसे निवेदन करें, हम लोग किसी चीज को प्राप्त करना चाहते हैं, प्राप्त करने के लिए प्रयास करते हैं, तो हमको क्या दिखाई देता है कि जब उस अंतिम अवस्था को प्राप्त कर लेंगे तो ही सुखी बनेंगे, और उस चक्कर में जो उस बीच का काल होता है ना, हम दुख में व्यतीत कर देते हैं, चिंता में व्यतीत कर देते हैं। जैसे कोई एक आम का वृक्ष लगावे तो उसके पीछे भावना क्या होती है, आम का फल आएगा और हम उसको खा करके सुखी हो जाएंगे। आम का वृक्ष आज आपने लगाया है और फल आने में कितना समय लगेगा, 5 साल कम से कम। तो 5 साल तक आप दुखी रहेंगे कि फल नहीं है, और कहीं 5 साल बाद फल ना आए तो और चिंता, एक आध 2 साल और बढ़ जाए तो चिंता बढ़ जाती है। मैं निवेदन करूं, जिस दिन उस वृक्ष को लगाऊं उस दिन से आप यह भावना करो कि देखो फल जब आएगा तो आएगा, ये वायु तो देगा, हरा भरा होगा, छाया देगा, वायु देगा, छाया देगा, टहनियां बढ़ जाएंगी, लकड़ियां मिलेंगी, बहुत तरह तरह से काम आएगा। तो निवेदन यही है कि शास्त्र का अध्ययन, और इसमें जब जब भी हम सब लगे, हम सभी लोग लगे, उस दिन से उसके पूरे फल को प्राप्त करेंगे। ये महत्यै प्रेरणायै धन्यवादाः। अधुना सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतिचरान् एतस्य कार्यक्रमस्य मुख्यातिथि महोदयान् प्रोफेसर अर्घनाथ चौधरी महोदयान् अहम् आह्वयामि यत् कृपया आगत्य अस्मान् उद्बोधयन्तु। यस्यांके च विभाति भूधरसुता देवापगा मस्तके हाले बालविधुर्गले च गरलं यस्योरसि व्यालराट् सोऽयं भूति विभूषणः सुरवरः सर्वाधिपः सर्वदा सर्वः सर्वगतः शिवः शशिनिभः श्रीशङ्करः पातु नः। अधिमञ्चम् आरूढाः कार्यक्रमस्य अध्यक्षाः अस्य परिसरस्य निर्देशकाः आचार्य रमाकान्त पाण्डे महोदयाः, सरस्वतातिथयः स्वामिनः ओम चैतन्य महाशयाः, विशिष्टातिथयः श्रीमान कमल शर्मा महोदयाः, सह निर्देशकाः प्रोफेसर श्री श्राम महोदयाः, आचार्य बोध कुमार झा महोदयाः, संयोजकौ आचार्य श्रीधर मिश्र, प्रोफेसर विष्णुकांत पांडे महोदय, उभौ अपि अस्माकं सम्मुखे विराजमानाः वन्दनीयाः सर्वेपि विद्वांसः, वाईएस रमेश महोदयाः, ईश्वर भट्ट महोदयाः, प्रमोद कुमार शर्मा महोदयाः, अन्ये सर्वेपि विद्वांसः। अस्य राजस्थान प्रदेशस्य विभिन्नेभ्यः कोणेभ्यः समायाताः प्रतिस्पर्धिन्यश्छात्राः तेषां च मार्गदर्शकाः सर्वेपि अभिनन्दनीयाः सन्ति, सर्वान् अभिनन्दामि। इयं स्पर्धा राजस्थान राज्य स्तरीय शास्त्रीय स्पर्धा। समयः अधिकः व्यतीतः, पुरस्कारार्थं भवन्तः उत्सुकाः सन्ति, अतः संक्षेपेण एव किञ्चित् वच्मि। शास्त्रीया स्पर्धा। शास्त्रं किं भवति? शासनात् शास्त्रं भवति। किं शास्ति शास्त्रम्? आचारं शास्ति, रीतिं शास्ति,
रीतिं नीतिं शास्ति राष्ट्रस्य व्यवहारं परिवारस्य व्यवहारं समाजस्य व्यवहारं प्रान्तस्य च व्यवहारं शास्ति कर्तव्यं शास्ति न केवलम् एतावदेव ज्ञान विज्ञानयोः यावत्यापि शाखाः सन्ति ताः शाखाः अपि शास्त्रं शास्ति। अत्र भवन्तः आगत्य शास्त्रीय स्पर्धां कृतवन्तः। यद्यपि अस्माकं सह निर्देशकैः उक्तं यत् पाठ्य सहगामिनी खलु इयं क्रिया। अस्तु, पाठ्य सहगामिनी इयं क्रिया, किन्तु अहं मन्ये मुख्यैव क्रिया इयं वर्तते। कुतः इति चेत् भवद्भिः प्रायः गुरुमुखात् शृण्वन्ति भवन्तः अधीतिः आवश्यकं, बोधः आवश्यकः, आचरणम् आवश्यकं, प्रचारश्च आवश्यकः। तत्र सर्वमाया महाभाष्यकारोऽपि चतुर्भिश्च प्रकारैः विद्योपयुक्ता भवति इति यदा वदति तदा आगमकालेनिति प्रथमं वक्ति। आगमकालः अस्माकं प्रायः सर्वेषां भवति सर्वदैव, यतोहि ज्ञानस्य अन्तं नास्ति, ज्ञानम् अनन्तं वर्तते, अतः उक्तं सत्यम् अनन्तं ज्ञानम् इति। पुनश्च आगमनात् परं स्वाध्यायकालः। भवन्तः गुरुमुखात् अत्र यत् शृण्वन्ति तत् गृहे गत्वा पुनः पठन्ति, सः स्वाध्यायः। पुनश्च प्रवचनकालः कः? अत्र या स्पर्धा सा प्रवचनकालस्य शिक्षा वर्तते। कथं वक्तव्यं, कया भाषया वक्तव्यं, केन प्रकारेण वक्तव्यं, के शब्दाः तत्र प्रयोक्तव्याः, येन संभाषणे प्रभावः आगच्छेत् इति प्रवचनस्य शिक्षा। अतः पाठ्य सहगामिनी क्रिया यद्यपि शास्त्रीय स्पर्धा वर्तते तथापि मुख्य शिक्षायाः अंगभूता इयं स्पर्धा वर्तते। पुनश्च अन्ते अत्रापि तदेव आयाति व्यवहारकालः। व्यवहारकालस्तु आजीवनं भवति। यद् भवद्भिः अधीतं, यच्च प्रवचने किञ्चित् शिक्षितम्, अधीतम्, अभ्यस्तं तत्सर्वं व्यवहारकाले कार्यं करोति। यथा अधुना विद्वांसः वदन्ति, भवन्तः शृण्वन्ति। अत्र केचन विजेतारः केचन न स्युः इति अहं न मन्ये। अहं मन्ये अत्र येऽपि अत्र आगताः सन्ति ते सर्वेपि विजेतारः सन्ति। कुतः इति चेत् सर्वप्रथमं यस्मात् महाविद्यालयात् भवन्तः समायाताः, तत्र स्पर्धां कृत्वा आयाताः, तत्रापि जयः आसीत्। पुनश्च अत्र राज्ये समायाताः, अत्रापि ते जिताः एव पुनः जिताः भविष्यन्ति इति बारं जयः एवञ्च लाभः। अत्र ये जयं प्राप्स्यन्ति तेषामपि अभिनन्दनं करोमि। ये च जयं न प्राप्तवन्तः, अत्र केवलं जित्वा आगताः, तेषामपि अभिनन्दनं करोमि। आशीर्वादः वर्तते, भवन्तः अग्रे निरन्तरं वर्धन्तां, जीवनं भवतां समेषां सुखमयं भवेत् इति। जयतु भारतं, जयतु संस्कृतम्। बच्चे चले जाएंगे। अच्छा, कराटे सब पूछ रहे अधुना पुरस्कार वितरणाय अहम् आह्वयामि डॉक्टर राकेश कुमार जैन महोदय, संस्कृत साहित्य विद्याशाखायाः आचार्य।
अस्यां स्पर्धायां ये मार्गदर्शिकाः सम्प्राप्ताः तेषां सम्माननं भवतु इति धिया तत्र आकारयामि नामानि कृपया आगत्य अस्माभिः स्वीकुर्वन्तु। तत्र कृपया तत् सम्मानयन्तु। सर्वे अतिथयः मुद्राः भवन्तः स्वीकुर्वन्ति यत् अस्माकं ये मार्गदर्शिकाः तेषां सम्माननं राजकीय वरिष्ठ उपाध्याय संस्कृत विद्यालय मौलिकतः डॉक्टर अंशुल कुमार दुबे वयं सर्वे कर्तव्यभिनः सदैव राष्ट्रपदानि अत्यन्तरं स्वागतं करोतु। आर्या कन्या सफलिताः आचार्यानन्तरं सूर्या चतुर्वे राजकीय वरिष्ठ उपाध्याय ज्योतिर्गो श्री रविकांत शर्मा महोदय राजकीय आचार्य महाविद्यालय जोधपुर का नूतन फोरम मीडिया राजकीय स्वनारायण आचार्य संस्कृत महाविद्यालय सुश्री भाग्य शारदे आई केंद्रीय संस्कृत विश्वविद्यालय का एकदम विपाशना जरूरी अधुना विविध स्पर्धाः ये प्रतिष्ठानं दत्तवन्तः तेषाम् अभिनन्दनं स्वागतं प्रक्रियते क्रमशः वृषभर्धनस्य पितृवर्याः अपि अत्र आगताः सन्ति। यं सम्पूर्णं सर्वगीता कण्ठस्थीकृतः
पुनः अस्मिन् बालके ये संस्काराः कृतवन्तः तादृशाः तस्य बालकस्य पितृवर्याः अपि अत्र सम्मान्यन्ते। व्याकरण स्पर्धायां या प्रथमं स्थानं लब्धवती सा अस्ति अंशिका जैन, केन्द्रीय संस्कृत विश्वविद्यालयस्य बालिका अंशिका जैन। द्वितीयं स्थानं लब्धवती केन्द्रीय संस्कृत विश्वविद्यालय जयपुर एव अनन्या जैन। तृतीय स्थानं लब्धवती श्री जैन। शीघ्रम् आगच्छतु। न्यायभाषणे प्रथमं स्थानम् अलभत् श्री सौरभ शर्मा, केंद्रीय संस्कृत विश्वविद्यालय श्री सौरभ शर्मा। द्वितीयं स्थानं राजकीय महाराणा आचार्य संस्कृत महाविद्यालय उदयपुर जैन। तृतीयं स्थानं प्राप्तवान् श्री दिगंबर संस्कृत महाविद्यालय हरिहंत जैन। कृपया छात्राः शीघ्रम् आगच्छन्तु इति। सांख्ययोग भाषणम् अस्यां स्पर्धायां प्रथमं स्थानं प्राप्तवान् केन्द्रीय संस्कृत विश्वविद्यालय जयपुर नंदन कुमार झा। द्वितीयं स्थानं प्राप्तवती उदयपुर गौरी जैन। स्थानं अलभत् तन्मय जैन। आश्रम कोलकाता तन्मय जैन। तन्मय ततः आगच्छतु। सर्वे प्रतिभागिनः कृपया ततः आगच्छन्तु। तृतीयं स्थानं वेदांत भाषणे वेदांत भाषणे प्रथम प्राप्तवान् विश्वविद्यालय वागीश कुमार। पुनश्च द्वितीयं स्थानं अलभत् तृतीयं स्थानं तत् उदयपुर आर्या जैन। वेदांत भाषणे पुनः साहित्य भाषणे आर्या साहित्य भाषणे प्रथम स्थानं प्राप्तवान् केंद्रीय संस्कृत विश्वविद्यालय जयपुर सुरेश चौधरी।
अथ च तृतीयं स्थानं प्राप्तवान् कुन्दपुत्रः जय श्री दिगंबर जैन आचार्य संस्कृत महाविद्यालय का अतिशय जैन स्पर्धास्ति जैन बौद्ध दर्शन भाषणम् अस्यां स्पर्धायां प्रथमं स्थानं प्राप्तवती सिमी जैन श्रीधर जैनाची संस्कृत महाविद्यालय का सिमी जैन द्वितीयं स्थानं प्राप्तवती केंद्रीय संस्कृत विश्वविद्यालय अनन्या जैन अनन्या जैन अस्ति तृतीयं स्थानं प्राप्तवती महिमा जैन केंद्रीय संस्कृत विश्वविद्यालय का महिमा जैन भारतीय विज्ञान भाषा इत्यस्यां स्पर्धायां न बताना भारतीय विज्ञान भाषा इत्यस्यां स्पर्धायां प्रथमं स्थानं प्राप्तवती श्रीमती विद्यालय लब्धवती केंद्रीय संस्कृत विश्वविद्यालय शाह चौधरी ईटा चौधरी ईशा चौधरी धर्मशास्त्र भाषणे प्रथमं स्थानं प्राप्तवती केंद्रीय संस्कृत विश्वविद्यालय जिया शर्मा अस्ति वा नास्ति अस्तु स्थानं श्री दिगंबर आचार्य संस्कृत महाविद्यालय आगम जैन स्पर्धायां एक एव प्रतिभागी अत्र पुरस्क्रियते स अस्ति आयुषी जैन श्री दिगंबर जैन आचार्य संस्कृत महाविद्यालय साधारण आयुषी जैन आयुर्वेद भाषण ज्योतिष भाषण इत्यस्यां स्पर्धायां केंद्रीय संस्कृत विश्वविद्यालय का इंग्लिश भाषण देवेश जयमान प्रथम स्थानं प्राप्तवान् देवेश जयमान पुनः द्वितीयं स्थानं पुनः श्री दिगंबर आचार्य संस्कृत विद्यालय छात्रां प्राप्तिं जनेया प्राप्तिं जनेया साहित्य शलाकायां
प्रथमं स्थानं प्राप्तवान् केन्द्रीय संस्कृत विश्वविद्यालय व्याकरणशालायां प्रथमं स्थानं प्राप्तवान् केन्द्रीय संस्कृत विश्वविद्यालय हर्षिल सारस्वत अथ च द्वितीयं स्थानं लब्धवती केन्द्रीय संस्कृत विश्वविद्यालय शाम्भवी त्रिपाठी अर्थशास्त्र शलाका स्पर्धायाम् एक एव प्रतिभागी अत्र पुरस्क्रियते केन्द्रीय संस्कृत विश्वविद्यालयतः अस्ति तुषार भारतीय शलाका स्पर्धायां स्थानं प्राप्तं केन्द्रीय संस्कृत विश्वविद्यालयतः ओंकार शर्मा अथ च द्वितीयं स्थानम् अलभत कुन्दपुन्द कहार दिगंबर जैन मुमुक्षु आश्रमतः अंकित जैन ज्योतिष शलाका स्पर्धा अस्यां स्पर्धायां प्रथमं स्थानं अलभत केन्द्रीय संस्कृत विश्वविद्यालय छात्राः दर्शक स्थानं अलभत राजकीय वरिष्ठ उपाध्याय संस्कृत विद्यालय मुदिता पंकज गौतम पंकज तृतीयं स्थानं प्राप्तवान् श्री ऋषिकुल ब्रह्मचर्य केशव काव्य शलाका स्पर्धा अस्यां स्पर्धायां प्रथमं स्थानं प्राप्तवान् केन्द्रीय संस्कृत विश्वविद्यालयतः संयुक्त स्थानं प्राप्तवती आर्य कंचता रक्षा छात्रा रक्षा कर्ता कन्या एवं स्वतंत्र विभाग पुनः द्वितीयं स्थानं प्राप्तवान् श्री ऋषिकुल ब्रह्मचर्य प्रियांशु पुरस्कारं दातुम् सादरं सविनयं प्रार्थये अस्माकं परिसरस्य प्रतिष्ठित आचार्य प्रोफेसर वाई सुमेश कृपया आगत्य पुरस्कारं स्वागतं करोतु। भगवद गीता कंठपाठ स्पर्धायां प्रथमं स्थानं प्राप्तवान् श्री ऋषिकुल ब्रह्मचर्य आश्रमतः अजय
इदानीं भवतां कर्तनं इत्यावश्यकता वर्तते। प्रथममेव स्थानमलभन् लघुबालकाः वृषवर्धनम् भगवद्गीता पाठस्पर्धायाम् एव प्रथमं स्थानमेव असौ बालकाः प्रथमं स्थानं प्राप्तवान् वृषवर्धनः। भगवद्गीता कंठपाठे एव द्वितीयं स्थानं प्राप्तवान् केन्द्रीय संस्कृत विश्वविद्यालयतः योगेन्द्र कुमारः। सुभाषित कंठपाठ स्पर्धायां प्रथमं स्थानं प्राप्तवती श्री राजकीय महाराणाचार्य संस्कृत महाविद्यालय सुहानी जैन। द्वितीयं स्थानं प्राप्तवती तथा एव राजकीय महाराणाचार्य संस्कृत महाविद्यालय प्रतीति चेतन जोशी। तृतीयं स्थानं अलभन् श्री ऋषिपुर ब्रह्मचर्य श्रीमताः दिशांत। अग्रिमा स्पर्धा वर्तते अमरकोश कंठपाठ स्पर्धा। अमरकोश कंठपाठ स्पर्धायां स्थानं प्राप्तवती कविता सेनी राजकीय वरिष्ठ उपाध्याय संस्कृत विद्यालय मोहितः कविता सेनी। द्वितीयं स्थानं प्राप्तवती श्री दिगंबर जैन आचार्य संस्कृत महाविद्यालय जैन। अमरकोश कंठपाठ स्पर्धायां तृतीयं स्थानं प्राप्तवती केन्द्रीय संस्कृत विश्वविद्यालय अष्टाध्यायी कंठपाठ स्पर्धायां प्रथमं स्थानं अष्टाध्यायी कंठपाठ स्पर्धायां प्रथमं स्थानम् अलभत वृषवर्धनः लघुबालकः श्री वृषवर्धनः। वयं सर्वे कर्तनध्वनिना अस्य बालकस्य उत्साहं वर्धनं कुर्मः। द्वितीयं स्थानं प्राप्तवान् केन्द्रीय संस्कृत विश्वविद्यालय जयपुरतः नीरज। तृतीयं स्थानं प्राप्तवती आर्य कन्या गुरुकुल शिवगंज दिया कुमारी। ठाकुर कंठपाठ स्पर्धा अस्यां स्पर्धायां प्रथमं स्थानं प्राप्तवती आर्य कन्या गुरुकुल शिवगंजतः वेदवती। तृतीयं स्थानं प्राप्तवती राजकीय महाराणाचार्य संस्कृत विद्यालय जैन। तृतीयं स्थानं प्राप्तवती तथा एव अपूर्वी जैन।
अस्यां स्पर्धायां प्रथमं स्थानं प्राप्तवती राजकीय वरिष्ठ उपाध्याय जगुनता कन्नू कुमारी। तृतीयं स्थानं अलभत श्री ऋषिकुल ब्रह्मचर्य तेजस्वी। अग्रिम स्पर्धा वर्तते उपनिषद कंठपाठ। अभी बैठेंगे देखिए कृपया सर्वे छात्राः अग्रे उपविशन्तु। रक्षणस्य उद्बोधनम् अवशिष्टमस्ति। वयं श्रुत्वा एव गच्छामः। उपनिषद कंठपाठ स्पर्धायां प्रथमं स्थानं प्राप्तवती मन्नत बानु। मन्नत बानु एषा छात्रा आर्यकन्या गुरुकुलस्य निबद्धिता अस्ति। तृतीयं स्थानं प्राप्तवान् श्री ऋषिकुल ब्रह्मचर्याश्रमतः अंकिता। तृतीयं स्थानं प्राप्तवती पूर्वा सांगला। चरक संहिता कंठपाठ स्पर्धायां एक एव प्रतिभागी अत्र पुरस्क्रियते। चूनुता अस्ति तदनः श्री ऋषिकुल ब्रह्मचर्याश्रम चूनुता। दर्शन सूत्र कंठपाठ स्पर्धायां प्रथमं स्थानं प्राप्तवान् मुद्गिनः श्री ऋषिकुल ब्रह्मचर्याश्रमतः मुद्गिनः। तृतीयं स्थानम् अपि तत एव सन्दीपः श्री ऋषिकुल ब्रह्मचर्याश्रमतः सन्दीपः अस्यां स्पर्धायां द्वितीयं स्थानम् अलभत। शास्त्रार्थ स्पर्धा। अस्यां स्पर्धायां छात्रौ चितौ त्रयोः नाम अहम् अत्र ब्रवीमि। प्रथमम् अत्र द्वावपि तत्र प्रथमम् एव मनीष प्रसाद विडारी। अस्य मनीष अस्तु परोक्षरूपेण धन्यवादः। समस्यापूर्ति स्पर्धायां अस्यां स्पर्धायां स्थानं प्राप्तं प्राञ्जल दशवरा केंद्रीय संस्कृत विश्वविद्यालयतः दशमवर्गः प्राचीन दशम। द्वितीयं स्थानम् अलभत अंकित जय। कृतकुंद ब्रह्मण गुरुवर्य आश्रम दूतातः अंकित जय। समस्या पूर्तौ एव तृतीयं स्थानं प्राप्तवान् दिशान्त श्री ऋषिकुल ब्रह्मचर्याश्रम चूतः दिशान्तः। अक्षर श्लोकी स्पर्धायां कृपया बालकाः निगच्छन्तु। अच्छा ठीक है। अक्षर श्लोकी स्पर्धायां प्रथम स्थानं प्राप्तवती कन्नू कुमारी। द्वितीयं स्थानं मोहिता। तृतीयं स्थानं दीक्षिता। प्रथमं स्थानं राजकीय वरिष्ठ उपाध्याय जगुनता। श्री ऋषिकुल ब्रह्मचर्याश्रमतः मोहिता।
तृतीयं स्थानं प्राप्तवती केन्द्रीय संस्कृत विश्वविद्यालयतः दीक्षिता। पुनः अस्यां स्पर्धायां विशिष्टपुरस्कारेण सहाय्यते निशान्त शर्मा। निशांत शर्मा ऋषिकुल ब्रह्मचर्य आश्रमतः निशान्तः। अन्तिमा स्पर्धा वर्तते शास्त्रीय स्मृति स्पर्धा। अस्यां स्पर्धायां प्रथमं स्थानम् अलभत अंकित बुद्धिमत्ता प्रमाण दिगंबर के मुमुक्षु आयु कोटाकाम अंकित जैन। तृतीयं स्थानं प्राप्तवान् प्रांजल दशहरा। तृतीयं स्थानं प्राप्तवान् श्री ऋषिकुल ब्रह्मचर्य आश्रमतः श्रवण। पुनः अस्यां स्पर्धायाम् अथवा अस्मिन् महोत्सवे ये स्वकीयं स्नेहं प्रकटितवन्तः तेषां सदस्यानामपि प्रमाणपत्रं दीयते। न्यायभाषणे कौन सा अरिहंत जैन तृतीय स्थानं प्राप्तवान् अरिहंत जैन। सदस्याः प्रमाणपत्रं कृपया शिक्षणं अत्र ये डॉक्टर मनीष टंडन गुप्ता अनन्या जैन अनन्या इसलिए सब सुपन देवकर शर्मा अनन्या प्रथमं स्थानं मीमांसा भाषणे प्रथमं स्थानं प्राप्तवती अनन्या। डॉक्टर रेखा कुमारी महोदय प्रोफेसर रेखा कुमारी। डॉक्टर राजेंद्र कुमार शर्मा महोदय श्री जैन महोदय डॉक्टर सुभाष महोदय डॉक्टर ऋषभ जैन महोदय श्री अनिल मीणा महोदय श्री राघवेंद्र शर्मा महोदय डॉक्टर नमिता बिंदु महोदया डॉक्टर किरण खींची महोदया महोदय अत्र कठिन परिश्रमेण स्वकीयं सहयोगमत्र कृतवती। रामकवेन वयं ध्वनिनामे अभिनन्दनं स्वीकुर्मः।
पुनः विशिष्टं योगदानं दत्तवती डॉक्टर किरण शिक्षि महोदय उच्चैः महोदयाः डॉक्टर अंजलि गौतम महोदय डॉक्टर सुखानंद कंटेय महोदय डॉक्टर चेतन कुमार महोदय डॉक्टर प्रकाश चंद्र यादव पोखरियाल गर्ग महोदय डॉक्टर रानी राजेश महोदय श्री सागर यादव महोदय तकनीकी सहयोग श्री सागर यादव महोदय श्री नरेश महोदय श्री नारायण सुवेदी स्वतंत्र डॉक्टर अभिनव उपाध्याय महोदय डॉक्टर अभिनव उपाध्याय महोदय डॉक्टर सत्यकाम आर्य महोदय डॉक्टर अभिनव महोदय श्री शिवनारायण महर्षि महोदय डॉक्टर विकासराम जैन महोदय डॉक्टर सत्यकाम महोदय डॉक्टर विकास जैन महोदय डॉक्टर पंडा महोदय डॉक्टर रजनीश पांडे महोदय डॉक्टर रेखा शर्मा महोदय डॉक्टर लक्ष्मी शर्मा महोदय शर्मा महोदय संस्कृति चक्रवर्ती श्री लक्ष्मी नारायण संजय का नाम बोलो, संजय का नाम बोलो। श्री संजय हाँ श्री संजय शर्मा राकेश कुमार जैन महोदय कर्नल ध्वनिराम सर्वे स्वागतम करोमि। सर्वे सम्माननीयाः अस्माकम् अतिथिमहोदयाः धन्यवादः। अधुना कार्यक्रमस्य आचार्य अत्र पुस्तकं पुस्तकेन असत् कर्तुम् इच्छति। एकवारं वयं सर्वे महोदयस्य अधुना अद्य कार्यक्रमस्य अन्तिमं सोपानम् अध्यक्षीय भाषणम् एतदर्थं सम्माननीय परमादरणीय निधीश महोदयाः प्रार्थयन्ति।
सच्चिदानंद रूपाय विश्वोत्पत्त्यादि हेतवे तापत्रय विनाशाय श्री कृष्णाय वयं नमः। राजस्थान राज्य स्तरीय शास्त्र स्पर्धायाः समापन सत्रेस्मिन् मुख्यातिथित्वेन सम्प्राप्ताः अस्माकं पूज्याः आचार्याः महान्तः शब्दशास्त्रोपासकाः आचार्याः अर्कनाथ चौधरी महोदयाः सारस्वतातिथ्यः स्वामी ओम चैतन्य महाराजाः विशिष्टातिथ्यः श्रीमन्तः कमल शर्माणः सह निदेशकाः श्रीराम महोदयाः बोधकुमार शाह महोदयः संयोजकाः श्रीधर मिश्र महोदयः सह संयोजकाः विष्णुकांत पांडेय महोदयः दिनद्वय व्यापिनी स्पर्धायां बहु सम्यक्तया सम्पन्नतांगता अहं भवतां समेषाम् अभिनन्दनं करोमि। विशिष्य तेषाम् आचार्याणां ये अत्र मार्गदर्शकत्वेन समागताः अस्मिन् साहित्ये अतिशीतलेयं वेला आत्मनः प्रावाणिकं गृहीत्वा आगच्छामि इति क्वचित् श्री भाष नाटकचक्रे स्वप्नवासो दत्ते अस्माभिः पठितं, किन्तु इदानीं शैत्यम् अति तीव्रतया अनुभूयते। तथैव अस्माकं ये निर्णायकाः सन्ति सर्वे प्रायशः गताः, किन्तु दूरदेशात् आगताः त्रिपुरात् आचार्य सत्यप्रकाश दुबे महोदयः अस्मिन् साहित्ये ते अस्माकं साहाय्यं कृतवन्तः। तथैव अस्माकं मित्रमणिः पूर्णचन्द्र उपाध्याय महोदयः, अन्येपि ये अत्र सन्ति भारतेन्दु पाण्डे महोदयः, ते सर्वेपि वस्तुतः मया प्रणम्यन्ते। अतीव कष्टेन ते आगताः। मम आह्वानम् अभविष्यत् चेत् कदाचित् मम गमने काठिन्यं भवितुमर्हति स्म। ये छात्राः अत्र समागताः, अत्र शैत्यमासीत्, न जाने कीदृशी व्यवस्था आसीत्। वयं तु गृहे शीतलताम् अनुभूतवन्तः अथवा अनुभवामः, तथापि ते येन केन प्रकारेण अत्र उषित्वा स्पर्धासु भागं गृहीतवन्तः। ये अत्र विजयं प्राप्तवन्तः तेषाम् अभिनन्दनानि, ये न प्राप्तवन्तः तेषां ततोपि अधिकम् अभिनन्दनं वर्तते, यतोहि ते आगामिनि काले पुनः आगमिष्यन्ति। स्पर्धानां परिणामः एतन्नास्ति यत् विजयश्रियं लब्धवान् अस्ति स एव वस्तुतः विजयी, या पराजयं लब्धवान् सोऽपि विजयी भवितुमर्हति, किन्तु अस्माकम् अध्ययने किञ्चित् निरन्तरता भवेत्। तो भवन्तः सर्वे ये अत्र स्थानं न लब्धवन्तः ते इतोपि अधिकं श्रमं कुर्वन्तु इत्येव अस्माकम् आशा वर्तते। अस्माकं कुलपतयः आचार्यः श्रीनिवास वरखेडी महोदयः ते देहल्यां स्थित्वापि सर्वत्र व्याप्ताः भवन्ति, श्रीनिवासाः सन्ति। तो यथा श्रीनिवासस्य गतिः भवति तथैव तेषाम् अद्यत्वे तु एतदपि अस्ति, किन्तु प्रति परिसरं न केवलं परिसरेषु अपि तु संस्कृतजगति सर्वत्र किं भवति इति तेषां परिज्ञानं भवति, चिन्ता भवति। कस्यचित् किमपि कष्टं तु नास्ति, ते पृच्छन्ति। तादृश कुलपति महोदयानां कृते वयं हार्दिकं धन्यवादं विदनुमः। अस्माकम् ईश्वर भट्ट महोदयः अत्र उपस्थिताः, वायुस रमेश महोदयः अत्र उपस्थिताः, एतेषां कृतेपि हार्दिकं धन्यवादं वितनोमि। ये अस्माकं समिति सदस्याः सन्, वस्तुतः तैरेव कार्यं सम्पाद्यते, अस्माभिस्तु किमपि न क्रियते, केवलं भवान् एवं करोतु। विष्णुकांत पांडे महोदयः ह्यः मम निद्राभङ्गं कृतवन्तः। प्रातः 6:00 दूरभाषं कृतवन्तः, चाय निर्मितमस्ति आगच्छन्तु, वने 5:00 एते गृहात् निःसृताः। एतदपि सूचितवन्तः यत् प्रवीणः यानं नीत्वा कुत्रचित् गतवान् अस्ति, कमपि नीत्वा। पूर्वं वयमपि कृतवन्तः तथा। वस्तुतः समिति सदस्याः अतीव तत्पराः आसन्। भवन्ति अस्माकं परिसरस्य इयं परम्परा वर्तते, किन्तु संयोजकानां श्रीधर मिश्र महोदयानां निर्देशने एते
अतीव तत्परतया कार्यं सम्पादितवन्तः। अतः सर्वान् समिति सदस्यान् अहं धन्यवादततिभिः सभाजयामि। अधिकं किमपि वक्तुं कालः नास्ति। पुनः पुनः धन्यवादान् वितीर्य विरमामि। अस्माकं झा महोदयः कोणे अतीव दीर्घं टोपां धृत्वा अत्र उपविष्टाः सन्ति। टोपवन्तः ये झा महोदयाः तेषां कृतेपि अहं धन्यवादान् वितरामि। धन्यवादः। तथापि ये पूजा औपचारिक ज्ञापनं साधनं मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। परम सम्माननीयाः अद्यतनस्य अस्य कार्यक्रमस्य मुख्यातिथयः मान्यमान्याः अस्माकं सर्वेषां अस्माकं सर्वेषाम् अभिभावकस्वरूपाः वैयाकरणधोरणीयाः आचार्य भट्टनाथ चौधरी महोदयाः एवं च सारस्वतातिथिरूपेण सम्प्राप्ताः संस्कृत भारतीयाः क्षेत्र संगठन मंत्रिणः अथ च विशिष्टातिथिरूपेण सम्प्राप्ताः स्वामी चैतन्य स्वामिनः महाराजः इतरे च अस्माकम् अस्य परिसरस्य पाण्याः निदेशक महोदयाः उपवच्चं विराजमानाः अस्माकं ज्येष्ठाः श्रेष्ठाः एवं च विविध शास्त्र पारंगताः आचार्याः मार्गदर्शकाः प्रियंसच्छात्राः समिति सदस्याश्च सर्वेभ्यः एकतन्त्रेण धन्यवादं वितरामि। यतो अस्माकं निदेशकवर्गेणैव धन्यवादस्य प्रक्रिया पूरिता वर्तते। भवन्तः सर्वे कृतवन्तः सन्ति। छात्राः दृष्ट्वा वयं प्रसीदामः। यतोहि लोके चिन्ता भवति यत् संस्कृतस्य इदानीं प्रचारः अस्ति न वा, संस्कृतस्य छात्राः सन्ति न वा, परञ्च भवन्ति सर्वे छात्रैः आगत्य एतत् प्रमाणीकृतमस्ति। इदानीमपि संस्कृताध्येतॄणां छात्राणां संख्या न्यूना नास्ति, वर्धते एव। विशेषतः अस्माकं दृष्टः जैन समाजस्य सहयोगः यः अस्माकं दृष्टः प्रतिविद्यालयेभ्यः असंख्याः छात्राः अत्र आगताः स्थानं च गृहीतवन्तः सन्ति। अतः कदाचित् प्राचीनकाले आसीत् जैन दर्शनं नास्तिक दर्शनम् अस्ति इति आक्षेपः आसीत्। इदानीमपि अस्माकं जैन छात्राः सांख्य दर्शने, वेदांत दर्शने, न्याय दर्शने, अन्यासु प्रतियोगिता आगम गृहीत्वा स्थानं च गृहीतवन्तः सन्ति। एवमेव सर्वे छात्राः आसु प्रतियोगितासु यदि भागं ग्रहीष्यन्ति चेत् नूनम् अस्माकं राष्ट्रं यथा पूर्वकाले गुरुः आसीत् विश्वस्य, इदानीमपि गुरुः भविष्यति। प्रधानमन्त्रिणः यत् लक्ष्यम् अस्ति यद् अस्माकं देशः विकसितः देशः स्यात् तथा भवितुमर्हति यदि शास्त्रस्य रक्षा स्यात्, संस्कृतस्य रक्षा स्यात्। अत्र अस्माकं कुलपति महोदयानां अहर्निशः प्रयासः अस्ति संस्कृतस्य विकासाय। तस्मिन् प्रयासे अस्माकमपि सर्वेषां सहयोगः भवेत्। एतावदेव उक्त्वा एकतन्त्रेण पुनः सर्वेभ्यः धन्यवादं वितीर्य स्वकीयां वाचम् अत्रैव विसृजामि। जयतु संस्कृतम्, जयतु संस्कृतम्, जयतु संस्कृतम्। धन्यवादः। धन्यवादः अस्माकं सेवकमहोदयेभ्यः। एकः प्रश्नः अस्ति यत् ये मार्गदर्शकाः आगताः तेषामपि प्रमाणपत्राणि सन्ति। कृपया डॉक्टर निमित्त भविता स्वीकरोतु इति निवेदनम्। पुनः सर्वे वदन्ति अद्य कार्यं शीघ्रं समाप्तम् अभवत्। तर्हि तस्य कारणमस्ति सञ्चालकौ द्वौ अपि जैनाः
पुनः रात्रौ ते भोजनं कुर्वन्ति पुनः प्रतिभागिनोऽपि तथैव सन्ति अतः सूर्यास्ततः पूर्वमेव कार्यस्य समाप्तिः अभवत् वयं राष्ट्रगानेन पुनः एकवारं कार्यक्रमस्य समाप्तिः भवति जनगण मन अधिनायक जय हे भारत भाग्य विधाता पंजाब सिंध गुजरात मराठा द्राविड उत्कल बंगा विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशीष मांगे गाहे तव जय गाथा जन गण मंगलदायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे वंदे धन्यवाद